శివాయ, ఓం నమ శివాయ అనేటువంటి శివుని యొక్క పంచాక్షరి మంత్రాన్ని జపం చేస్తూ ఉండాలి. అక్కడ మీకు ఒడ్లు, నువ్వులు, పేలాలు కల్పించినటువంటి ఒక పళ్ళెం ప్లేట్ ఇచ్చాము, విస్తరాకిచ్చాము. పుల్లలు ఉన్నాయి, పక్కనే సమిధులు ఉన్నాయి. ఒక పక్క నెయ్యి ఉంది, ఒక నెయ్యి వేస్తుండండి, ఒకరు పుల్లలు వేస్తూ ఉండండి, ఒకరు ఒడ్లు, నువ్వులు కలిపినటువంటి కూడా వేస్తుండండి. ఓం నమ శివాయ మాత్రం మొదలకండి. నాగరాజ్ గట్ట ఫోన్ చేయి, ఫోటోస్ నాగరాజ్. కొబ్బరికాయలు ఉన్నాయా లేదా చూడండి, లేకపోతే చేయొద్దండి. ఏ ఎందుకు అంత చేసినారు? కొంచెం వేయండి, తొక్కలేరు మంట.
नमः पूर्वजाय च प्रजाय च स्वाहा नमो मध्यमाय च भगवाय च स्वाहा नमो जगन्याय च विद्याय च स्वाहा ओम नमः सौभ्याय च प्रसर्याय च स्वाहा ओम नमः याम्याय च क्षेम्याय च स्वाहा ओम नमः उर्वर्याय च भुजाय च स्वाहा ओम नमः श्लोक्याय च धान्याय च स्वाहा ओम नमो वन्याय च क्षाय च स्वाहा ओम नमः स्तवाय च प्रतिष्ठवाय च स्वाहा नमः आश्वेनाय च शुद्धाय च स्वाहा ओम नमः शूराय च इंद्रे च स्वाहा नमो वर्गणे च रोदिने च स्वाहा नमो बिल्विने च कोचने च स्वाहा ओम नमः इंद्रियाय च विद्याय च स्वाहा ओम नमो वाचाय च देशाय च स्वाहा ओम नमो वासुव्याय च वासुराय च स्वाहा ओम नमः सोमाय च रुद्राय च स्वाहा ओम नमः स्थांगाय च अरणाय च स्वाहा ओम नमः शिंगाय च वज्रे च स्वाहा नमो उग्राय च भीमाय च स्वाहा नमो अग्रे वदाय च दूरे वदाय च स्वाहा नमो हंत्रे जनीयसे च स्वाहा नमो उक्षेद्योहिने च स्वाहा नमो स्थानाय स्वाहा नमः शंभवे नमयोपवे च स्वाहा नमः शंकराय च महेश्वराय च स्वाहा नमः शिवाय च शिवतराय ओम नमः सिकत्याय च प्रवाह्याय च स्वाहा नमः एरण्याय च प्रपक्षाय च स्वाहा नमः किंकुशलाय च क्षेणाय च स्वाहा ओम नमः कपर्दिने च प्रस्थे च स्वाहा ओम नमः घोषाय च विषयाय च स्वाहा ओम नमः सत्याय च गेशाय च स्वाहा ओम नमः खाचाय च भुवेशाय च स्वाहा ओम नमः हृदयाय च मेषाय च स्वाहा नमः पादव्याय च रजस्याय च स्वाहा ओम नमः शुष्काय च हरिचाय च स्वाहा ओम नमो लोप्याय च स्वाहा नमो ऊर्म्याय च स्वाहा ओम नमः प्रज्ञाय च प्रतिष्ठाय च स्वाहा नमो पौर्माणाय च पिग्ददे च स्वाहा नमः अक्रिददे च प्रकृददे च स्वाहा ओम नमो वक्रेभ्यो देवानारुदेभ्यः स्वाहा ओम नमो क्षिणगेभ्यो देवानारुदेभ्यः स्वाहा ओम नमो विचिन्वकेभ्यो देवानारुदेभ्यः स्वाहा ओम नमः आनिर्भेभ्यो देवानारुदेभ्यः स्वाहा ओम नमः आनिवकेभ्यो देवानारुदेभ्यः स्वाहा दावेन्द्रपुष्पदेवते त्रन्नीललोहित येषां पुरुषाणां येषां पशूनां महविहर्मा रोमो येषां किञ्चनानुपदो स्वाहा यादेव शिवातनो शिवा विश्वाहा वेशति शिवा रुद्रप्रणीतौ स्वाहा मानव महात्मानार्पमानक्षतप्रमाणक्षतम् मानवदेवमोदमानप्रियामानस्तत्त्वोत्करेश स्वाहा मानस्तोकेतने मानायुष्मान घोषमान अश्वेश्वरेशः वीरान्मानप्रभावितोवलश्मन्तोरुल्लादेवते स्वाहा आराते भोगोदवर विघ्नेक्षेत्मेराय नमस्ते अस्तु रक्षाचनो अधिजनेव भुज्यराचनैशर्मैश्चतिपरः स्वाहा ओम तभी सुगंधक सदव्युवान मृदन्न विभक्तमुखं वडाचरित्रे रुद्रस्वानो अन्यन्ते अस्मिन् उपन्दसेना स्वाहा हरिनोत्रसेतर्वणक्तप्रत्वेशतधर्मत्रगायोः अवस्त्रामग्वस्तुमेत्वस्तोकाय प्रणयायमुदे स्वाहा ये विष्णुमशिवतम शिवानस्तु मनाभव फलमे वृक्ष आयुधं निधाय कृत्यं वसाना आचरकराकं विप्रदागे स्वाहा विजयदेवयोः नमस्ते अस्तु भगवः यास्ते सहस्रकं हेतयोन्यमस्पन्निमपगुवा स्वाहा नमस्कार सहस्रदावा भूगोस्तवयेतेह आशामीशानो भगवः पराचिता मुखात्मदे स्वाहा सहस्राणि ये रुद्रा विभूम्या तेषां सहस्रयोजने वदन्वानन्दमुदे स्वाहा महाचन्द्रवेऽन्तरिक्षे भवानि तेषां सहस्रयोजने वदन्वानन्दमुदे మళ్ళొక్కసారి నీళ్ళు ఇవ్వకూడదు వాళ్ళకి. नील दीवाशंकरः शर्व अक्षमाचराः प्रयोजने वदन्वानन्दमुदे स्वाहा బిజీలో ఉంటారు వాళ్ళు ఇప్పుడు కదా నీళ్ళు తాగేసి లేరు ये वृक्षे सत्पिञ्जराणि लग्ने वाव्योहिताः तेषां सहस्रयोजने वदन्वानन्दमुदे स्वाहा ये अन्येषु विद्यन्ते पात्रेषु विपदो जनानो तेषां सहस्रयोजने वदन्वानन्दमुदे स्वाहा ये अन्येषु विद्यन्ते पात्रेषु भोजनानो तेषां सहस्रयोजने वदन्वानन्दमुदे स्वाहा ओम ये पदापदक्षे एव भूगोल विद्युतः तेषां सहस्रयोजने वदन्वानन्दमुदे स्वाहा ये तीर्थानि प्रचरन्ते सगावन्तो जन्यः तेषां सहस्रयोजने वदन्वानन्दमुदे स्वाहा ओम ये एतावन्तच्च भूयावन्तच्च दिशो रुद्रावसस्त्रे तेषां सहस्रयोजने वदन्वानन्दमुदे स्वाहा रुद्रेभ्यो ये पृथिव्यां येषामन्नमिषवस्तेभ्यो च प्राचेर्दशदक्षिणार्च प्रदेशेर्दशोदीचे दशोर्ध्वास्तेभ्यो नमस्ते नोमृदन्तदेयं विष्णोजश्च नोद्वेक्षितं भोजन्भे ददामि स्वाहा ओम नमो रुद्रेभ्यो
सूर्यस्ते ज्योतिष प्राचीतश दक्षिणादश प्ररीचीतशोदी चीतशोस्वास्तेभ्यो नमोस्ते नमो विष्णु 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 मोजं वेदामि